शुभं प्रभदेवी ज्ञानाद्यं सर्वकार्यसिद्धरूपं श्रीदेवरूपं महाज्ञानरूपिणी वेदविशान्तरूपिणी कालधामशनप्रदीविशान्तहं त्रिशूलभाविद्यरावण्यरोपत्यं सर्वं कार्यं सिद्धि शुभमङ्गलं ज्ञानाद्यं ब्रह्मं उपासनदोषं प्रान्तसुवदं स्वाद्यं प्रभदेवताज्ञानरूपिण्यं वेदं वरुणसंदात्तं सर्वदा सर्वदोषनिवर्धनाद्यं सामुण्डोऽसुराधन्यं देवरूपिण्याहिनीं बालाभ्रमेश्वरायिनी देवं देवरूपिण्यायं ब्रह्मं ब्रह्मस्थानं सुबालं सर्वदेवन्यं सरस्वती अवतारिणी श्रीललिताम्बिका ललितप्रदेयं वाताविशं भवदेवतं कृपानन्दं सर्वागार्यं सिद्धि सर्वं सुपाष्टं देवताज्ञानरूपं ज्ञानं योगं वरुणासं सर्वदा शब्दपत्रोवं ज्ञानं वरुणाष्टं वरुणपाधन्यं कृपानन्दं कृपानन्दं कृपाकटाक्षाष्टं सर्वदोषं निवारणीं बालाम्बिकाय भैरव उपासिनीं देव उपन्याय रूपिणीं ज्ञानं वरुणपष्टम् अवताररूपाय नमस्ताष्टम् अवतारिणीं देववरुणप्रदायिनी कालाग्निदेवस्वष्टाय रूपं महादेवदायिनीं उपासनम् ॐ श्रीं ह्रीं भट्